वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। गतवर्गे यंग लुक अंत विषय अजंत धातूनां रूपाणि दृष्टवन्तः किल। अजंत न तो अजंत आकारांत धातूनाम् आकारांत धातूनां यङन्त रूपाणि। केचित् आकारांत धातवः सन्ति यथा धा धा मा घ्र इत्यादि आकारांत धातवः। अन्ये धातवः अपि सन्ति यजन्त धातवः, तेषां रूपमपि तेषां रूपाणि अपि आकारान्ताः भवन्ति। कथम्? आदेशे उपदेशः औपदेशिकधातूनां एचः स्थाने अशिति प्रत्यये परे आकारः आदेशः भवति। तेन जै तथा म्लै छो इत्यादि धातवः सन्ति किल, एजन्त धातवः, ते आकारान्त धातवः भवन्ति। यथा द्यै द्या भवति, ग्लै ग्ल्या, म्लै म्ला, छो छा इत्यादि। अस्माभिः दृष्टुं कर्तव्यं धा धातोः धा दुदाञ् दाने इति धातोः रूपं किं यङ् लुक् अन्तरूपं दादाति अथवा दादेति। अत्र एकं सूत्रम् अस्ति, मुख्यसूत्रं। किं तत्? किं सूत्रं? यङो वा। यङो वा सूत्रेण किं भवति? यङः वा कुत्र अस्ति? कुत्र अस्ति? सप्तम अध्याये तृतीयपादे अस्ति।
सप्तम अध्यायस्य सप्तम अध्याय तृतीयपादस्य कः विषयः? इट् आगमः एव किल? ईटागम तत्र अस्ति 35तम सूत्रम् आदधातुकस्य इट् बलादेः इति सूत्रमस्ति किल? आदधातुकस्य आदधातुकप्रत्ययानाम् इट् आगमः भवति। कदा इट् आगमः भवति? यदि धातोः यदि प्रत्ययानाम् आदिवर्णः वल् भवति तर्हि भवति। यदि धातुः इट् धातुः अपि सेट् धातुः अपि सेट् धातुः भवितव्यः तर्हि प्रत्ययानाम् आदधातुकबलादि आदधातुकप्रत्ययानाम् इट् आगमः भवति। आदधातुकस्य इट् बलादेः इति 35तम सूत्रे उक्तमस्ति। अस्मात् सूत्रात् पूर्वं यानि सूत्राणि सन्ति तेन इट् आगमः निषिध्यते। अस्मात् परम् इत्युक्ते 36 सूत्रतः यानि सूत्राणि वर्तन्ते परसूत्राणि तानि सर्वाणि तेन किं भवति? इट् आगमः विकल्पेन भवति प्रत्ययस्य आदधातुकवलादि आदधातुकप्रत्ययस्य। तत्रैव अस्ति यङोवा इति सूत्रम् 94तम सूत्रं किल यङोवा इत्युक्ते किं? यङोवा इत्युक्ते यङः उत्तरस्य अलादि सार्वधातुकपितः सार्वधा कदा भवति इट् आगमः? कस्य भवति? आदधातुकस्य एव किल? किन्तु अत्र सार्वधातुकस्य इट् आगमः भवति। पित् सार्वधातुकस्य इट् आगमः भवति। हलादि पित् सार्वधातुकस्य इट् भवति विकल्पेन यङ् उत्तरस्य यङः उत्तरस्य धातुः अनन्तरं यङ् प्रत्ययः अनन्तरं किं तेन यङन्त धातवः एव सनाद्यन्तः धातवः इति सूत्रेण अनन्तरं अलादिपित् प्रत्ययः यदा लकाररूपं लट् लङ् इत्यादि रूपं इत्यादि रूपं यदा इष्यते तत्र किं करणीयं? तिङ् प्रत्ययानां योजनं करणीयं। तत्र तिप्त शीसिप्त इति प्रत्ययानां योजनं करणीयं। तत्र यदि प्रत्ययः सार्वधातुकप्रत्ययः अलादि सार्वधातुकप्रत्ययः पित् भवति तर्हि इट् आगमः भवति विकल्पेन। येषां प्रत्ययानां सार्वधातुकप्रत्ययानां पित्वम् अस्ति वदतु। केषां सार्वधातुकप्रत्ययानां के प्रत्ययाः सार्वधातुकप्रत्ययाः पित् भवन्ति? लकारस्य न तिप् सिप् मिप् तिप् सिप् मिप् अस्ति किल? लट् लकारे ति सि मि परस्मैपद एते त्रयः प्रत्ययाः पित् भवन्ति सार्वधातुकपित्। अन्ये अपि प्रत्ययाः तद्वदेव लङ् लकाररूपे अपि लङ् रूपमस्ति। तकारताम् अन् सकारातं त अम्ब इति परस्मैपदरूपाणि आत्मनेपदरूपाणि अपि अस्ति किल? तत्रापि परस्मैपद क्षम्यतां तत्रापि परस्मैपद प्रत्ययाः तिप् सिप् मिप् सकार सकार अम् इति एते प्रत्ययाः पित् भवति। किन्तु तत्र अम् न तु हलादि अजादि। उत्तम लङ् लकारस्य उत्तमपुरुष एकवचन प्रत्ययः अम् तत्तु अजादि न तु हलादि। यद्यपि पित् तथापि अजादि। किन्तु तकार सकार पित् प्रत्ययः। लोट् विषये
वदतु लोट् विषये के प्रत्ययाः पित् प्रत्ययाः अस्माभिः दृष्टं पूर्वं प्रत्यानं विषये चर्चा कृता बहु पूर्वं पूर्वं कृता गत कृष्णु अब्दे कृता अस्माभिः मया के प्रत्ययाः पित् प्रत्ययः इति लोट्लकार विषये लोट्लकारे परस्मैपद प्रथम पुरुष प्रत्ययः तु पित् भवति मध्यम पुरुष प्रत्ययः न पित् सेहि अपिच्च इति सूत्रेण पित्वं न भवति पित्वं पित्त निषेधः भवति आनीयाव आव आम इति एते पित् प्रत्ययाः तद्वत् आत्मनेपद प्रत्ययः अपि उत्तम पुरुष प्रत्ययः अपि पित् भवन्ति एव अतः लोट् लकारे सप्त पित् प्रत्ययाः सन्ति तेषु एकः एव अलादि सार्वधातुक पित् अवगच्छन्ति वा Yes, ji. आडुत्तमस्य पिच्च इति सूत्रेण आट् आगमः भवति उत्तम पुरुष प्रत्ययानाम् अतः आनी आव आम ऐ आवहि आमहि एते पित् अपि भवन्ति अतः पित् प्रत्ययाः षट् पित् प्रत्ययाः अनन्तरम् अत्र एकः प्रत्ययः अपि अस्ति तु मध्यमपुरुषे एकवचनप्रत्ययस्य पित्वं निषिद्धः भवति देः हि अपिच्च इति सूत्रेण लिङ्लकारे के प्रत्ययाः पित् प्रत्ययाः एते प्रत्ययाः लिङ्लकार प्रत्ययाः सर्वे अजादि प्रत्ययाः सर्वे अजादि सर्वे किं अजादि सर्वे प्रत्यय पित्वारा पित् परस्मैपदी पित्वं no ji वाट् पित् all परस्मैपदा आल् परस्मैपद सर् पित् प्रत्ययस् अப்புறம் நம்ம தான் पित् இல்லையா வந்து பித்து सर्वे प्रत्ययाः न पित् ना पित् ओके सर्वे प्रत्ययाः अपित् प्रत्ययाः एव none of them is पित् okay something I thought it's all a pit all are deemed to be kit kit therefore okay. they don't enjoy pitvam एते प्रत्ययाः अदन्तगण प्रत्ययाः अदन्तगण इत्युक्ते किम् 146 step 146 तिङ् प्रत्ययानां कृते ये प्रत्ययानां कृते यदि अङ्गानि यदि अङ्गस्य अन्ते अवर्णः अस्ति सः अदन्त अङ्गः अदन्त अङ्गम् इति उच्यते तथा प्रथम गण धातूनां विषये तथा दिवादिगण धातूनां विषये अपि तुदादिगण धातूनां विषये अपि चरादिगण धातूनां विषये अपि तत्र किं भवति तिङ् प्रत्ययानां कृते अङ्गानि अदन्ताः एव भवन्ति किल अङ्गानि अदन्ताः एव भवन्ति कथम् अदन्ताः भवन्ति भवादिगणे विकरणप्रत्ययः शप् भवति तेन धातुः प्लस् शप् तिङ् प्रत्ययानां कृते अदन्ताङ्गं भवति तुदादिगणे दिवादिगणे अपि धातुः प्लस् शन् तिङ् प्रत्ययानां कृते श इति य अस्ति किल अदन्ताङ्गं भवति तद्वत् एव तुदादिगणे अपि तुदादिगणधातूनां तुद् प्लस् श तिङ् प्रत्ययानां कृते अकारः एव अस्ति अङ्गः अदन्ताः इति तद्वदेव चुरादिगणे निच् प्रत्ययं योजयित्वा नूतनधातुः तत्र शप् प्रत्ययं योजयित्वा नूतनधातवः आतिदेशिकधातवः सनाद्यन्तः धातवः इति सूत्रेण धातवः एव तेन
वादिगणे एव ते अन्तर्गताः भवन्ति। अतः शप्रत्यं योजयित्वा तत्रापि तिङ्कृत्यनं कृते अदन्ताः एव भवन्ति। अतः ते अदन्त अङ्गाः अदन्तगणाः अदन्तगणाः अदन्ताङ्गाः अदन्ताङ्ग धातवः न तु धातवः वक्तुं न शक्यते। तिङ् प्रत्ययानां कृते अदन्ताः भवन्ति द्वादिगण धातवः द्विवादिगण धातवः तुदादिगण धातवः तथा चतुरादिगण धातवः। अन्ये धातवः न तु अदन्ताः अनदन्ताः। आनदन्त अत्र PowerPoint मध्ये यत् दृश्यते ते अदन्तगणविषये एव ईत् ईताम् ईयुः ईः ईतम् ईत इयम् इव अनदन्त विषये रूपाणि किं लिङ्लकार रूपाणि याति यातां युः याः तत् द्रष्टुं शक्यते। कृ धातोः रूपं लिङ्गरूपं पश्यतु। कुर्यात् यात् अस्ति किल याताम् अस्ति वा युः याः यातं यात् यां याव याम इति अत्र सर्वे हलादि सार्वधातुक प्रत्ययाः किल। अदन्त तथा अनदन्त अदन्त अदन्त अङ्गाः अनदन्त अङ्गाः ते तत्र तस्मिन् विषये अस्माभिः पूर्वं विस्तारेण एकनिमिषं PDF फैल् कुत्र अस्ति। अदन्त गणः अनदन्त गणः पूर्वं पठितवन्तः। अदन्त गणः अनदन्त गणः गणः इति न तु गणः इत्युक्ते न तु प्रथमगणः द्वितीयगणः इति। गणः इत्युक्ते अदन्त अङ्गे ये प्रत्ययाः भवन्ति प्रथमगणधातवः चतुर्थ षष्ठ तद्वत् दशमगणधातवः ते अदन्त गणः इति। अदन्त गणः न तु गणः इत्युक्ते अत्र भ्रमः मास्तु। गणः इत्युक्ते प्रथमगणः वा द्वितीयगणः तत्तु न अङ्ग इत्यर्थः। अदन्त अङ्गं तिङन्तप्रत्ययानां कृते अत्र पश्यतु तीतः अन्ति सीतः तमीवः महः ते इते अन्ते इति एतानि रूपाणि तत्र लिङ् रूपाणि ईति इताम् इयुः ईः इतम् इत इयम् इव इम ई भवति अथवा ई अपि भवति। अत्र ह्रस्वैकारः वा दीर्घैकारः तत्र कोऽपि भवतु। तत्र किं भवति अदन्त अङ्गेन यदा प्रत्ययः मेलनं भवति किं भवति अत्र ह्रस्वः इकारः अथवा दीर्घैकारः आ प्लस् इ गुणः एव भवति। यद्यपि इत् इताम् इयुः इहि इतम् इत इयम् इव इम ह्रस्व इकारः एव श्रूयते तथापि मया अत्र उक्तम् अस्ति तत्र PowerPoint मध्ये ईत् ईताम् इयुः किमर्थम् आत्मनेपदे ईत ईयताम् ईरन् इति अस्ति किल तद्वदेव अत्रापि ईत् ईताम् इयुः समानरूपं भवतु इति कृत्वा ईत् ईताम् इयुः इति उक्तम् अस्ति। अत्र कोऽपि दोषः नास्ति। इत् भवतु अथवा ईद् भवतु गुणः एव भवति। अदन्त अङ्गेन सह यदा प्रत्ययस्य मेलनं भवति तदा गुणः एव भवति। एते सर्वे अदन्त अङ्ग कृते प्रत्ययाः कथं भवति इति अत्र उक्तम् अस्ति। पश्यतु अनदन्त अङ्ग इत्युक्ते द्वितीयगण धातवः तृतीयगण अन्ये धातवः तत्र अपि एतावत् भवति। तीतः अन्ति सीतः तमीवः भवतु ते आते न तु इते। अदन्तविषये इते अनदन्तविषये आते ता आतां ज इति एव अस्ति किल प्रत्ययः किं प्रत्ययः
अतः आते एव अदन्त विषये आकारस्य स्थाने इकारादेशः अतः ते इते अन्ते इति अदन्त विषये उक्तमस्ति तत्र आते ते आते इते तत्र इते आते अते ते आथे द्वे इति पश्यतु लिङ् लकाररूपं तत्र लिङ् प्रत्ययः यात् यातां युः याः यातं यात यां याव याम ईत ईयाताम् ईरन् ईताः ईयातम् ईद्वम् एतत् सर्वं दृष्टमेव पूर्वं किल आम् Yes, जी. विस्मृतवन्तः सर्वे Yeah. पठितुमा இல்லையா படிச்சோம். please check the documents must be there with you Yeah, it's there. so यङ् लुङ्गन्त विषये इदानीं किं भवति पश्यामः एकनिमिषं तत्र यङ् लुङ्गन्त विषये किं भवति कृपया पश्यतु ते ते पति ते अन्ति अथवा अत्र पश्यतु अत्र अनदन्त गणः अस्ति किल तीतः अन्ति एकनिमिषं लिङन्त विषये तस्य रूपं किं भवति लिङन्त यङ् लुकन्त प्रत्यय रूपाणि यङ् लुगन्त प्रत्यय रूपाणि अत्र पश्यतु यङ् लुङन्त प्रत्यय रूपाणि अत्र अदन्त अदन्त इति न आवश्यकम् तत्र ति इति हलादि सार्वधातुक पित् प्रत्ययः किल वदतु आं वा न वा Yes, जी. कति Yes, जी. पित् प्रत्ययाः सन्ति अत्र यङ् लुङन्त अत्र यङो वा इति सूत्रेण हलादि सार्वधातुक पित् प्रत्ययस्य किं भवति ईटागम. इटागम अथवा ईटागम पश्यतु किम् उक्तम् अत्र यङ् लुक् प्रत्ययस्य क्षम्यताम् इटागम इटागम एव न तु ईट किल इटागम एव भवति पित् सार्वधातुक ऑप्शन ए गेट इटागम वेदान्त कौमुदी लदेः सार्वधातुकस्य इट् भवति तेन एव दादेति इति रूपम् एकनिमिषं तत्र इटागम भवति यङ् लुक् प्रत्ययानां परस्मैपदरूपं यङ् लुगन्त धातूनां परस्मैपदरूपाणि भवन्ति वा वदतु
Young look. यङ् लुक् Parasmipadi only, no? प्रत्ययानां परस्मै Parasmipadi only. Parasmipadi only, no? क्षम्यताम् आत्मनेपदरूपाणि भवन्ति वा? No. यङ् लुक् प्रत्ययानां परस्मैपदरूपाणि एव भवन्ति, न तु आत्मनेपदरूपाणि। Pade only. तत्तु अत्र अस्मिन् लेखे उक्तमस्ति। तत्र young look one can only happen when young follows. Doesn't follow. Okay. Yeah, here it is. Last class you have explained about that. Yeah, Yananta will have Yananta will have but Atmanipadam and young young look look will have will have only Parasmaipadam, you said, yeah. Yeah. Correction also we made that. Padi was there, Padam you made it. कुत्र अस्ति? First paragraph. First paragraph, right? First paragraph. यङन्त यस्तनादि प्रत्यय सिङन्त टेक आत्मनेपद प्रत्यय. Okay. Takes only Parasmaipada endings. अत्र अस्ति this form. However, it takes Parasmaipada endings only. Young look anta takes Parasmaipada endings only. अतः आत्मनेपद रूपाणि न भवन्ति. भवति. अतः अत्र ते इते अन्ते चे इते अते इति रूपाणि न भवन्ति. ते प्रत्ययाः आत्मनेपद प्रत्ययाः न भवन्ति एव. अत्र आत्मनेपद रूपाणि न भवन्ति. तेन किं करोमि? अत्र एते आत्मनेपद भवति. आत्मनेपद लट्लकारे आत्मनेपद प्रत्ययाः. आत्मनेपद प्रत्ययाः परस्मैपद प्रत्ययः परस्मैपद प्रत्ययः न भवन्ति एव. तेन अत्र किमपि नास्ति. यङ् लुक् विषये परस्मैपद प्रत्ययाः एव भवन्ति धातोः. न आवश्यकम्. अत्र एतदपि न आवश्यकम्. एतदपि न आवश्यकम्. अत्र हलादि पित् सार्वधातुक प्रत्ययाः सन्ति. तित् सित् नित्. इङोचि इङोवा इति सूत्रेण इट् आगमः विकल्पेन भवति. तेन किं भवति? इति इति अन्यरूपम्. सि चि वदतु. इ वदतु. Isi. न तु इसि. कथम् इसि भवति? इषि षत्वं Ishi. भवति. Oh, Shatvam. पदान्त सकारस्य तत्पादेशः. मि इमि इति लट् रूपं भवतु. लङ् रूपं कथं भवति? तत्रापि आत्मनेपद प्रत्ययाः न भवन्ति एव. आत्मनेपद प्रत्ययाः परस्मैपद प्रत्ययेषु के प्रत्ययाः अलादि सार्वधातुक तत्र द्वौ प्रत्ययौ स्तः किल. प्रथमपुरुषे एकवचन प्रत्ययः तकारः. तत्र इट् आगम विकल्पेन भवति. यङोवा इति सूत्रेण इत्. अत्र सः इति पदान्तसकारस्य स्थाने विसर्गादेशः भवति. अथवा इहि न तु इह. इहि अस्ति किल. तेन किं भवति? इस् इति पदान्त
सकारः पदान्तसकारस्य स्थाने सकारस्य किं भवति शतं भवति वा सजुषोर् पदान्तसकारस्य अत्र अपदान्तसकारस् पदान्तसकारस्य स सजुषोरुः सूत्रेण विसर्गादेशः इस् विसर्गादेश अथवा इस् सकारः अथवा इस् इत्युक्ते किम् इहि भवति एव इहि अहं यद्यपि एतत् यद्यपि प्रत्ययः सार्वधातुक प्रत्ययः तथापि अजादित्वात् आगमः न भवति अलादि सार्वधातुक प्रत्ययस्य एव विकल्पेन इट् आगमः इदानीं लोट्लकार विषये तत्रापि अजादि किमिति आत्मनेपद प्रत्ययानाम् आत्मनेपद प्रत्ययाः न भवन्ति एव सर्वे परस्मैपद प्रत्ययाः तद्वत् आत्मनेपद प्रत्ययाः आत्मनेपदी इति न भवति आत्मनेपदी परस्मैपदी धातोः एव आत्मनेपदी परस्मैपदी परस्मैपद प्रत्ययाः अत्रापि अस्ति हलादि सार्वधातुक इति कति प्रत्ययाः सन्ति सार्वधातुक हलादि सार्वधातुक वित् एकः एव हलादि सार्वधातुक वित् तस्य रूपम् इटहम् इतु इति रूपम् अन्ये प्रत्ययाः सार्वधातुक पित् प्रत्ययः अजादेयः सः किं भवति तत्र इट्टागमः न भवति एव लिङ्लकार विषये तत्र तु तत्र किम् अस्ति सर्वे सार्वधातुक अपि सो सर्वे सार्वधातुक अपि प्रत्ययाः सर्वे सार्वधातुक अपि न तु अलादि अपि अतः इट्टागमः न भवन्ति एव एते प्रत्ययाः इङ्लुकन्तानाम् एते प्रत्ययाः स्मर्तव्याः गतवर्गे दा धातोः रूपं दृष्टं दा दाति अनन्तरं तदा दा देति इति रूपं तदा इति इङ्लुकन्तम् इति प्रत्ययं योजयित्वा दा ददाते किं रूपं तत् दादेति न ददा द्वित्वमपि भवति किल दादेति दादेति तस्मात् दादेति इति रूपं दृष्टं दादेति एते सर्वे अलादि सार्वधातुक अपित् एव अतः अत्र एतानि एते सार्वधातुक एते प्रत्ययाः लुङ् यङ्लुक् विषये एते प्रत्ययाः सन्ति तेन किं भवति रूपाणि इदानीं पश्यतु दादाति लट्लकाररूपं दादातोः दादाति दादातः दादान्ति दादासि दादातः दादाथ दादामि दादावः दादावः अन्यरूपं किम् अस्ति दादेति दादातः दादा इति रूपं किल दादा इति धातुः दादेति दादातः दादन्ति अन्यरूपं समानमेव पित् प्रत्ययानां विषये एव विकल्पेन इट् आगमः अतः प्रथमपुरुष एकवचन एव रूपद्वयम् अस्ति दादाति अथवा दादेति अन्यरूपाणि दादातः एव दादातः दादान्ति तद्वत् एव दासि देशी दादातः दादामि दादेमि दादावः दादामः लङ् रूपम् अदादात् इति एकं रूपम् अन्यरूपम् अदादेत् अदादाताम्
अदादा दन् अदादान not अदादन अदादान अदादाह अदादेदह अदादातम अदादात अदादा अदादा अदादाम अदादाम अदादाव अदादाम लोट रूपम दादातु दादेतु दादातां दा दान्तु इत्रापि दन्तो इति न भवति यदि वयम् उच्यते क्षम्यतां दोषः अत्र दादा प्लस ई रूपं किं दादाहि दादानि दादा एकं रूपमेव भवति इतः न भवति दादाहि दादातं दादात दादानि दादाव दादाम अत्रापि आत्मनेपदरूपं न भवति एव परस्मै आत्मनेपद प्रत्ययः परस्मैपद प्रत्ययः लिंग विषये दादायात् कृपया साइट मध्ये दृश्यतां रूपाणि यत् रूपाणि अस्माभिः उक्तानि तानि सम्यक् दादायात् अस्ति वा दादायात् दादायात् दादायुः दाद्यात् दाद्यात् प्रथम एकवचन रूपं किं दाद्यात् दाद्याद् इत्युक्ते किञ्चित् कार्यं भवति किं कार्यम् इदानीम् एकम् उदाहरणं पश्यामः दादा इति तु अरदन्त इदानीं लिङ् उदाहरणसहितम् अत्र किं कुर्मः न भवति एकनिमिषं किं करोमि दा धातोः यङ् लुगन्त या दा धातोः यङ् लुगन्त रूपाणि अत्र पश्यतु दा धातोः इदानीं रूपं किं भवति अत्र दा दाति दा दाति दा देति दा दातः दा दान्ति एतानि रूपाणि एव अस्ति किल वेब्सैट् मध्ये कृपया पश्यतु विधिलिङ्ग् लकार यङ् लुनन्ते लट् लकारे अनन्तरं विधिलिङ्ग् पश्यामः लट् रूपं दा दासि तद्वत् दा देशि दा दातः दा दात दातः दातः प्रथमपुरुष द्विवचनमपि दातः दातः करिच will apply. करिच कथं करिच How do you get दातः? तत्र आकारस्य आतो लोप इति च इति सूत्रमस्ति लोपः भवति आतो लोप इति च अभ्यस्तयोरातः by that आकारलोपः तेन सूत्रेण आकारस्य लोपः आतोलोप इति च किल तेन चिन्तयामि तदेव सूत्रमिति आकारान्तदातुनम् आकारस्य लोपः भवति लोपं कृत्वा दातः इति रूपं भवति एङ्गन्त प्रथमपुरुष एकवचनरूपं दा प्रथमपुरुष एकवचनरूपं दादाति अथवा दादेति तत्तु अस्ति किल सम्यक् अस्ति दादाति दादेति दादासि दादेशि दादामि दादेमि दकार दा प्लस इ दादेमि इति रूपम् अत्र किं भवति दातः दादातः दादातः अत्र दादा इति धातुः तस् प्रत्ययं योजयित्वा अत्र सूत्रम् अस्ति किं सूत्रं चिन्तयामि आतोलोप इति च
अथवा दादा इति श्नाभ्यस्तयोः अतः लोपः Shnabhyaste, yeah, yoratah. अभ्यस्त अंग प्रत्ययानां कृते अंगस्य संज्ञा किम् अस्ति दादा इति द्वित्वं कृत्वा दादा इति अभ्यस्त संज्ञा अस्ति किल श्ना मया उक्तं किल पूर्ववर्गे श्नाभ्यस्तयोः श्नात् इति नवमगण गणप्रत्ययः अभ्यस्तयोः किं भवति हलादि सार्वधातुकप्रत्यये परे आकारस्य लोपः भवति श्नाभ्यस्तयोः अतः लोपः एव न तु आतो लोप इति क्षम्यतां ततो अन्यत्र तस्य प्रवृत्तिः भवति न तु अत्र अभ्यस्त अङ्गमस्ति अतः आकारस्य लोपं कृत्वा दद् एव अस्ति अतः करिच अत्र करिच इति दात्तः इति रूपं दात्तः तद्वदेव अत्रापि दादा प्लस्तः दत् अनन्तरं करिच दात्तः अत्र किं भवति वः अत्रापि श्नाभ्यस्तयोः हलादि सार्वधातुक कित् ङित् प्रत्यये परे अत्रापि आकारस्य लोपः दाद्वः इति रूपम् तद्वदेव अत्रापि अत्रापि दाद् मः इति रूपम् अत्र अस्ति दादा प्लस अन्ति अजादि श्नाभ्यस्तयोः किन्तु श्नाभ्यस्तयोः किं क्षम्यताम् इ अलि अगोः अस्ति किन्तु दा धातु गुसंज्ञक धातु अतः इ अलि अगोः न भवति नाभ्यस्तयोः अतः लोपः इति सूत्रं गतवर्गे अपि दृष्टं किल अन्यसूत्रमपि दृष्टम् इ अलि अगोः अजादि प्रत्यये परे किं भवति तत्र हलादि सार्वधातुक प्रत्यये परे श्नाभ्यस्तयोः अतः लोपः हलादि प्रत्यये परे किं भवति तत्र ईकारः आदेशः भवति इ अलि अगोः किन्तु तदपि अत्र न भवति किमर्थम् अगोः इति गुसंज्ञकं वर्जयित्वा इति उक्तं किल श्नाभ्यस्तयोः पश्यतु श्ना अभ्यस्तयोः अतः लोपः इति अभ्यस्तस्य आकारस्य लोपः भवति कदा भवति ङिति सार्वधातुक प्रत्यये परे कीदृशः ङिति सार्वधातुक प्रत्ययः अत्र न उक्तं किन्तु अत्र उक्तम् इ अलि अगोः अलादि सार्वधातुक कित् ङित् प्रत्यये परे आकारस्य स्थाने ईकारः आदेशः भवति गुसंज्ञक धातूनां धातून् वर्जयित्वा किल Shamyatamji, here they are using Adi Prabhutibhya Shapah. Adiprabhutivya. So they are bringing Hati only, not Anti ji. That's okay. We'll come there. That is different. Anti for Jontaha, it is for Adantanga. Then we have another sutram Atma. It is for Atma. It is Atmane Padeshu Anataha. Anyata sutram asti Adabhyastat sutram asti. Yes. Don't worry, we'll see that later. That is what they are using, and that we will see because anyway Abhyastat Angat Kim Bhavati Jakarasya Sthane At Adesha Bhavati Natu Ant. सूत्रपाठम् अस्ति वा पश्यतु ओके तत्तु पश्यामः अनन्तरम् अत्र एतत् पश्य श्नाभ्यस्तयोः आतः लोपः इति सूत्रेण किं भवति तत्वर्गे अस्माभिः दृष्टं जानाति जानीतः जानन्ति दृष्टं किल श्नाभ्यस्तयोः आतः लोपः इति सूत्रेण सार्वधातुक कित् ङित् प्रत्यये परे आकारस्य लोपः भवति श्ना भवतु अथवा अभ्यस्त अंगं भवतु आकारस्य लोपः अन्य सूत्रम् अस्ति इ अलि अगोः इत्युक्ते किं गुसंज्ञक धातुं वर्जयित्वा अन्येषां धातूनां हलादि सार्वधातुक कित् प्रत्यये परे ईकारः आदेशः भवति अत्र किम् अस्ति अत्र अन्ति इत्युक्ते अति इति अजादि सार्वधातुक प्रत्यय अतः अस्य सूत्रस्य प्रसक्तिः तत्र न भवति श्नाभ्यस्तयोः अतः लोपः भवति तेन किं भवति आकारस्य किं भवति दादा आकारस्य लोपः अवगम्यते वा प्रीदा I think that they are using a different one. That's what I asked. what is the different one They brought in
Adi Prabhu Dibya Shapah G, then Ati they have used. Then they have Why you are used holding to that alone? No, that is fine. That is later. That is later. Adi Prabhutibhyaha Shapaha is okay. but idu Why Adi? Ji, Huh? that they have not the Gusanya adu kaanamenga. சொல்றது புரிஞ்சுக்கல அப்பனா. Gusanya is not that sutra is not applicable. E ali agogo is not applicable. I am saying why it is not applicable. That must be known. Then only Shnabhyasya Ataha Lopa will apply. Yeah. Not understanding what I said. Okay, Ji. Oh, it's See, not applicable. So you not applicable. Here we have done the last class. In fact, last class we have done this. Shnabhyasya. See my notes here. Dada plus tas. Do you see? There we have done Shnabhyastayoho Ataha Lopaha. So then Bhagavachanam, they have not done Bhagavachanam, I will do here. Dada plus Shap plus Pratyaha, Kaha Pratyaha. Dada plus G, I take G. G. Dada plus G. Adiprabhati, Sarvatra Adiprabhati, Dada is the duplication. After that, Shap comes. What happened to Shap? Shapa, what happened to Shap? Shapaha Lopaha. Lopaha. That is what we have done. Ah. Everywhere we have done the same thing. It's not something new. Why this website you are saying? Adiprabhatiya Shapaha Lopaha Bhavati Eva. Once we have Dada, then Dada is, that is why Adiprabhratibhyaha Shapaha, then Shap comes, then Shap becomes Luk Bhavati. Adi is Adadi Ganasya Shapaha Luk Bhavati. Prabhratibhyaha iti Shapaha Shap Bhavati. Sarvada Tatra Pratyaha Bhavati. Sarvadatka Katri Sarvadatka Shap Bhavati. Shapaha Kim Bhavati. Shapaha Adi Prabhratibhyaha iti Sutrena Tasya Lopaha Bhavati. Uttameva atra. Uttana likitam. Okay. Ka sanya. Adi Prabhati 2-4. 2472. 2472. Then Dada plus Ti Dada iti Yamava iti Sutrena Itaham Kruta Dada iti Rupa. Then here the same thing we have done in this class. Na abhyastayoha ataha lopaha. This sutra says akara of the abhyastanga. Angasya akarasya lopaha bhavati. Kada bhavati. Okay, let me explain. Right? I will delete it also. Akarasya. Then akaranta angasya akarasya. Akarasya. Two things happen. Karya dvayam bhavati. Lopaha eka karyam. Anya karyam. Tasyasthane ikaraha adesha. Kada lopaha bhavati. Ajadi sarvadatuka kiti ngiti pratyये pare आकारस्य लोपः भवति उक्तमस्ति स्नाभ्यस्तयोः अतः लोपः इति सूत्रेण अन्यत् सूत्रम् अस्ति तत्र उक्तमस्ति हलादि स्नाभ्यस्तयोः अतः लोपः इति अस्मिन् सूत्रे न उक्तः अजादि प्रत्ययः इति किन्तु अस्माभिः ज्ञातुं शक्यते अन्य सूत्रे अलादि इति उक्तम् अस्ति अतः अत्र अजादिः एव भवति इति अजादि प्रत्यये परे लोपः भवति अलादि प्रत्यये परे ईकारः आदेशो भवति आकारस्य स्थाने अवगच्छन्ति वा पुरीदा Yes, sir. E ali agogo there very clearly said aladi sarvadatuka pratyये pare. Whereas shnabhyastayoho ataha lopaha, where it is said what pratyaya should follow, is it said? No. No. If aladi sarvadatuka pratyये pare ikaraha adesha bhavati tarhi sarvadatuka kiti pratyये pare akarasya lopaha bhavati iti uktam asti kada ajadi sarvadatuka pratyये pare.
अत्र अस्मिन् सूत्रे इ अलि अगोः तत्र अन्य अंशमपि अस्ति गुसंज्ञक धातून् वर्जयित्वा दादातु गुसंज्ञक धातु yes or no Yes, yes, Ji. therefore we cannot apply this, we have to apply only this for all because this is not applicable इकारादे कदापि न भवति आकारस्य लोपः एव भवति यदि अजादि भवतु अथवा अलादि भवतु कोऽपि भवतु understand Hmm. therefore this alone is applicable अतः अत्र दादा प्लस तस् स्नाभ्यस्तयोः आतः लोपः इति सूत्रेण आकारस्य लोपः भवति लोपं कृत्वा दात्तः इति रूपं right Yes, Ji. now understand Yes. Dada plus G, then अधिप्रभृतिभ्यः शपः तेन शप् प्रत्ययः भवति तस्य किं भवति Shapa se look. Shapa, look back. का संज्ञा अधिप्रभृतिभ्यः शप 2 4 2, 4, 72. 72 तेन शप् भवति शपः लुप् Look कर्तरि सार्वधातुके शप् इति सूत्रेण 3168 इति सूत्रेण शप् भवति अधिप्रभृतिभ्यः शपः सूत्रेण शपः लुक् भवति प्रत्ययरूपे प्रत्ययलक्षणं न लुमताङ्गस्य किमपि न भवति इदानीं दादा प्लस जी इति अत्र जी अस्ति सूत्रपाठं पश्यतु जोन्तः इति सूत्रम् अस्ति सूत्रपाठं कुत्र अस्ति जोन्तः एकनिमिषं सूत्रपाठ this is the सूत्रपाठ 7 section that 3 Yuvaranakau the sutra that is sutra pata 713 जकारस्य स्थाने अन्त आदेशः भवति जोन्तः इति उत्सर्गसूत्रम् अभ्यस्ताद् अंगात् उत्तरस्य जकारस्य स्थाने कः आदेशः भवति अत्र अभ्यस्त अंगम् अस्ति अतः जोन्तः अतो जोन्तः अदभ्यस्तात् इति सूत्रेण अकार प्लस ई अतः जकारस्य स्थाने अत् आदेश तेन अति एव भवति न तु अन्ति सूत्र 714 अजादि सार्वधातुक प्रत्यय परे पुनः इत्युक्ते अत्र नाभ्यस्तयोः आतः लोपः सूत्रेण आकारस्य किं भवति लोपः भवति लोपं कृत्वा किं रूपं दाद् प्लस अति दादति तदेव रूपं दादति इति रूपम् अत्र इत् आगमः न भवति अजादि प्रत्ययत्वात् अत्र प्रत्ययः तु अजादि प्रत्ययः न तु अलादि अपितपि अतः इत् आगमः न भवति एव तेन रूपं किं भवति दातः दाद् प्लस अति दादति इति रूपं किल दातः दादति अत्र तद्वदेव दादा प्लस त हलादि सार्वधातुक ङित् प्रत्यय परे आकारस्य श्नाभ्यस्तयोः अतः लोपः तेन लोपः भवति अनन्तरं कैच सूत्रेण दात्थ दादासि दादेशि दात्तः दात्थ इति रूपाणि किल लङ् रूपं कथं भवति लङ् रूपं तत्र अट् आगमः भवति दादा अस्ति दादा इति धातुः अलादि धातोः अट् आगम अजादि धातोः अजादि धातूनाम् आट् आगम अत्र अजादि
अदादा प्लस अत्र प्रत्ययः अस्ति अलादि सार्वधातुक इत् प्रत्ययः अतः विकल्पेन इट् आगमः भवति तेन किं रूपं भवति पश्यतु अदादा प्लस तकार कीदृशः प्रत्ययः अत्र श्नाभ्यस्तयोः अतः लोपः भवति वा न न भवति। No, भवति na bhavati. अलादि प्रत्ययः किन्तु पित् प्रत्ययः अलादि सार्वधातुक पित् प्रत्ययः अतः अतः किम् अतः आगमः न भवति एकनिमिषम् डिलीट तदपि डिलीट इदानीं पश्यतु रूपम् अदादा प्लस तकार तेन रूपं किं भवति अदादात् एव अन्य रूपम् अदादा प्लस इत् आ प्लस इ Adadet. अदादेत् Det. इति रूपम् मध्यमपुरुष एकवचनम् अदादा पदान्ते किम् अस्ति सकारः Sakara. अदादाः So adadaha. अत्रापि अदादे प्लस अदादा प्लस इस् Adadehe. हे अदादेः इति रूपम् अम् इति ततो अलादि Adada. अजादि पित् प्रत्ययः अतः इट्टागमः न भवति अदादा प्लस अम् Adada. आम् का सन्धिः कः सन्धिः सवर्णदीर्घ Savarnadikha सन्धिः एव Akasavarnadikha. अकस्सवर्णदीर्घ Nadirka. अदादा प्लस ताम् अलादि सार्वधातुक पित् प्रत्ययः तेन किं भवति श्नाभ्यस्तयोः अतः लोपः अदात् Lopaha. अनन्तरं करि च तेन Adatham. अदाताम् अदादा प्लस तम् अत्रापि अदात् अदात्तम् अत्रापि अदादा प्लस व आकारस्य लोपः अदाद्व तद्वदेव अत्रापि अदाद्म अत्र अदादा प्लस त अदात् अदात अदादा प्लस अन् अत्रापि अष्टाभ्यस्तयोः आतः लोपः भवति वा Ataha lopaha. अत्र न श्नाभ्यस्तयोः yes. आतः लोपः अस्ति श्नाभ्यस्तयोः श्नाभ्यस्तयोः अतः लोपः भवति एव श्नाभ्यस्तयोः अतः लोपः किन्तु अत्र अन्यसूत्रमस्ति जेर्जुस् इति सूत्रमस्ति जेर्जुस् इति एकं सूत्रमस्ति तत्र उस् कुत्र अस्ति तृतीय अध्याये 34109 जेर्जुस् इति 34108 तत्र 34109 अस्ति सिजभ्यस्त विधिभ्यः अभ्यस्त तदेव आवश्यकं पश्यतु सूत्रपाठे अभ्यस्त अङ्गस्य किं भवति जेगे जुस् तत्तु लिङ् लकारे भवति भवेत् भवेतां भवेयुः किल भवेत् भवेतां भवेयुः जेगे उस् भवति किन्तु अत्र उस् इति अनुवृत्तिः 108 जेगे उस् इति जेगे स्थाने उस् सिजभ्यस्त विधिभ्यश्च तेन अभ्यस्त अंग अभ्यस्तात् उत्तरस्य जेगे स्थाने उस् आदेशः भवति अत्र किम् अस्ति अत्र दादा इति अभ्यस्त अंगमस्ति वा अंगमस्ति किल अभ्यस्त दादा इति अभ्यस्त अंगम् प्रत्ययः जेगे जुस् इति सूत्रेण जे जुस् जकारस्य उस् आदेशः भवति किन्तु केन सूत्रेण जे सिज् अभ्यस्त विधिभ्यश्च सूत्रेण जेगे स्थाने उस् आदेशः भवति तेन उस् अत्रापि
स्नाभ्यस्तयोः आतः लोपः सूत्रेणाकारस्य लोपः लोपं कृत्वा तकार प्लस अदादुस् पदान्त सकार तत्र ऋत्वादेशः अनन्तरं विसर्ग अधादुः अदादुः इति रूपम् अवगम्यते. Yes. Yes, Jay. So Jer juice, it is ling lakara. In fact, ling lakara rupam, we know we have practiced all those things. Bhavet bhavetam, bhaveyuhu. Bhaveyuhu. How you comes? J juice. In the place of J ke sthane us adesha bhavati. Adesha. Right? Jer Then juice. bhava plus us. Bhava plus us. Bhava. A plus U. Bhave. Bhave. A plus U, how can be bhave? A plus U. How can be O bhave? varno. O varno. Then usya padantat un sutram. We must have seen bhave, all this usya padantat. Then what happens? Usya padantat sandhi sutra. Sutra asti 6172 samhitayam adhikare vartate samhitayam pashyatu. Usi apadantat. दृश्यते वा कुत्र अस्ति सूत्र संख्या का उस्य पदान्त दृश्यते किल 90. उसी अपदान्तात् अपदान्तात् उसी जेर् जुस् तत्र उसी अस्ति किल जेर् जुस् उस्य पदान्तात् तेन किं भवति पश्यतु उस्य पदान्तात् 61 92. 92 okay no that is number is 96 Oh, sorry, 96. Yeah, 6. अपदान्तात् अपदान्तात् अवर्णात् उस शब्दे परे उस शब्द कदा भवति जे के स्थाने उस आदेश भवति तदेव उस शब्दे परे पूर्वपरयोगो पररूप एकारादेशः भवति पररूप which is a that will be the adesha. So example bhava plus or any other example. So pura paryoho pararupaha adesha bhavati. Okay. Simple example. Bhava it's not given for budhatu. For budhatu, okay, for adantanga it will not apply. This is usi apadanta. Sorry, Kshmita. Apadanta ityukte kim? Apadanta means it's not adantanga, right? Apadantat uttarasya usi pratyaya pare, right? Yes. So when it is apadanta, katam budhatu bhavati. Budhatu tu adantanga eva. Ukarandra. Right? That is adanta, it is ajantanga, right? Baba. Budhatu is adanta, bu plus sha plus. Then we have the jer juice by that, right? So usi apadanta. Suppose this will not apply, Namitam. So bhaveyuhu, that's padanta, that is J will be replaced by, of course, will be replaced by us. But there what happens? We have bu plus sha plus. The pratyaya is in ling lakara. Yasut agama comes. That ya becomes ya. I don't know whether we saw all those things. Therefore, bhaveyuhu iti rupam. Anyway, I will Yeah, type I here. think you told me Yasut. You told us. I will type here and then delete. As per budhatu. Budhato ho ling lakara vishaye bu plus sha plus. Bu plus sha is bhava, right? Bhava plus, then we have us pratyaya je he jus ling lakara. Then we have one yasut agama. Yas comes. Apadanta sakara will become lopaha. Ya will be replaced by ya. Then yakara lopo verbally by that sutra. This also goes away. Then here only it up. What happens? This is only for ling lakara. Ling Yasutta. lakara. Yes. Yasut agama ling lakara. Siyut agama for
the Atmanipad Pratyaya. Yasutva Parasipad Pratyaya. Okay. Okay. So now, yes. Then what happens here? A plus E is, let's say, Yasutahava, that E comes, Hadantanga Uttarasya, that Ya will be replaced by Ya. Dekara Lopaha happens. Then we have E. We have E, right? So now, fine. That A plus E, this A plus E will become Ye. Yeah. A. Bhave. Puraparayoho, then Puraparayoho, sorry, that this Shamita. I did a mistake. That Yasutagma, Yas, Yuho. Sakara goes away, and Ya is Ah. replaced by Ya. Yakara will not become Yakara, Lopahavati, Lopo, Vyor, Vali. Baladi, not Baladi. So Ya plus O is U. A plus E is Ye. Therefore, Bhave use. Bhave Yuhu, Iti Rupam. Okay, that Yasu Tagava, Prasmai Pada Pratyanam, Yasu Tagama Bhavati, Yasu Prasmapadeshu, Atudataha. Yasu Prasmapadeshu. Yes. So Yasu Tagama comes for the Pratyaya, and Yasut content is Yas, Apadanta Sakara will go, and Ya is replaced by Ya. This Yakara also become Lopa in other cases. But in the case when followed by Val, but here Ajadi Pratyaya, Yakara si Lopa Hana Bhavati, Ataha A plus E is Ye, Bhave, Yakara Lopa Hana Bhavati, Kshamitam, Ya plus O is U, then Bhave U. That's how you get. Okay. But Atra Kim Bhavati, Atra, which is here is Adaditi Rupam, Adad plus Jer juice, that is Jer juice, that is next sutra, Abhyasta, which Sich Abhyasta, Sichi Abhyasta, Vidibhyascha, Sutrena, J Kestane us Adeshaha, because this is Abhyastanga, Anadantanga, Abhyastanga, therefore it will get us Adesha, then Ajadi Sarvadharta Kapit Pratyaya, therefore Akari se Lopaha, and then therefore we get Adadu, Dadu. Adaduhu iti Rupam. Okay, then Lot Vishya, Lot is, Rupam is, there also, one minute, I will remove this. This is not required. So now we have Dada. Dada plus 2, Dada plus Itu. Atra Ekaha eva Aladi Sarvadhatuka Pit Pratyaha. Whatever Pratyaya you see here, it's all copied from the general Pratyaya. So we have to change accordingly. Okay. So now Dada. Dada plus 2. Dada. Dada plus 2, Dada 2. The Akara Shnapyaste Atah Lopaha Bhavati. Because Aladi Sarvadhatuka, it is with Pratyaya, therefore 2 will not go. And here Dada plus E, Dade 2, Dada 2, Dade 2. Similarly, here Dada plus E. Dada plus E, Kim Bhavati Atra. Dada plus E. That E becomes Lopaha in the case of Adantanga, but in the case of non-Adantanga, it will not become Lopaha. It becomes E. There we have another specific rule, that is for Gusangika Dhatu. Gusangika Dhatu, this Abhyasa Gusangika Dhatu, that E Pratyaya, what will happen? And Abhyasasya Lopaha Bhavati. Abhyasa will become Lopaha. So Da will become Lopaha, Da plus E. And also, what will happen? In the place of Gusangika Dhatu now, Akarasya Sthane, Ekaraha Adeshavati, Tena Dehi. Dehi, it looks like a Lotlakara of Dadatu. Same only, Lotlakara also Dadatu, Rupam is Dehi only. Here also Dehi. Dadatoho, Lotlakara Rupam Dehi,
Yang lunganta dadatu rupamapi dehi, rupam dehi, but that is different. Huh? Rupam dehi, jayam dehi is, that is dadatu. Rupam is samanam. Please note. We have not yet, we don't know we have not seen the sutra, don't worry, just note dehi. And here is dada plus ani. This is saradhatuka pit. Therefore, akara will not become lopaha by shnabhyastayoho ataha lopaha. We cannot make it. Therefore, what will happen there? Dada plus ni is, ani is, dada ni, only Dada. savarna dirgha sandhi. Therefore, similarly, dada, similarly we have dada plus ava, Dadava. dadava, just add. Dadava, dadama. And here, dada plus tam. Dada plus tam, akarasya lopaha, then karicha, datam. Right? Similarly here also, dada plus tam, ashnabhya chivata lopa, karicha, datam. And here it is, dada plus antu. Antu is for, again, antu is for the adantanga. If it is abhyasta, atman, abhyasta, then we have adabhyasta by the sutra. G will be replaced by At- atu only, no ant, only atu. So dada plus atu, the form would be again stabhyasya vata halopaha, datu, the rupam. These all these adantanga, these forms, da, pratyayas and all we have learned once upon a time. Yep. Okay, that if you remember, it will be good. Otherwise, the yanta, the forms is difficult to derive it. You have to know the pratyaya, adantanga, and anadantanga, and we are dealing with anadantanga. So therefore, anadantanga, what are the pratyayas? And tesham vikaraha sarve jnatavyaha. Katam pratyayanam vikaraha. You have sent that this thing. Adanta, yeah, the PDF notes, is that there. PDF file you must be having, yes. Yes. The ling rupam is same, dada plus anadi saradhatika kit, but therefore what will happen? Snabhyastayaho ataha lopaha dada dadya iti rupam. So similarly here also the same thing, da, dyaha, ta, yam. This is where I also did the mistake because I didn't know that. I didn't. I forgot, even though I said Shnabhyastayaho ataha lopaha, we applied in the last class. I said I forgot to apply it. Here also, dada plus us, same thing. If it is followed by then what will happen? As we did before. Then Pusprataya follows. Just know that the jehe jus, right? Yeah, Then, so yeah, the same thing. That here also Same. what will happen? That dada plus us. Dada plus us. so you You get get the form. Yasut Yeah. So Agama. Yasutagamalam vandaparanda us. Okay. Ah, Yasutagama will come. It is not directly us. Yes, of course. The pratyaya is us. Yasutagama will come. Yasut parasmi padeshu. Ya will be replaced by ya. So therefore you have yuhu. And now it is ajadi sarodhatuka pratyaya. Therefore a will become lopaha akara. Therefore dad plus see, that Yes. E will come only for Adantanga, not for this. Okay, please note. That's what I said. This E will come, that Yasutagama will come for the Pratyaya, Us Pratyaya. Yasutagama will come, and that Sakara go away. Ya will be replaced by Ya only for Adantanga. Here it is not Adantanga, it is Ya only. Here only Usi Apadantat will apply. Therefore, by that you get A plus U, you get U. A plus U, Usi Apadantat. Then you get Pararupa, Us will be the Adesha. Therefore, Dad plus Us, you have the form Dad Yuhu. Yes. Difficult to understand, huh?
So that we have to know Usya Padanta. Usya Padanta Sutram says, what does it say? Please see. Applicable for 690. Anadantanga. It is Sandhi actually. Avarnanta, Apadanta Avarnanta. Here we have Dada. Dada is not at the end of the Padam. When Us follows, Purva Parayavasthane, Pararupaha. Pararupaha is what? Who will be the Adesha? So, example, here you can see Dada plus G, J reduced by that, Us Adesha comes. Now, Usi Apadan, this Snabhyastayoho Ataha Lopaha by that, Akara goes away. Now we have Dad plus Us, right? Yes. And also what Pratyaya is J, Jus, but Yasut Tagama is that, right? Don't Yes. forget that. Yasut is, yes, Takara goes away. Yeah. Ya will be replaced by Ya only for Adantanga. And here we are dealing with Anadantanga. So, Therefore, Ya will be there. It will not go. That is why we have Yat, Yatam, Yuhu, Yaha, Yatam, Yata iti. Now, here only Usi Apadanta apply. Usi, when it follows the Apadanta A, Purva Parayavasthane, Pararupam Kim U, that will be the Adesha. A plus U will not become O, is U, therefore U. Therefore, we have the form Dad Yuhu. Think about that. This Yanganta Rupa is important. Just Pratama Purusha Ekavachanam alone is not sufficient. We want to do elaborately, we will do in the next class. Then take and do for one all the forms. Right? yes. This is Yangan Lukanta, this is the problem. Yanganta, this is not the problem, simple. Yanganta is Ya is there, therefore it is Adantanga, like first conjugation, but here it is not. Okay, we'll stop here. Om Purnamadah Purnamidham Purnat Purnamudachyate Purnasya Purnamadhaya Purnamevavashishyate Om Shanti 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 Hari Om Shri Gurubhyo Namaha Hari Om Dhanyavadaha. We will do next class. You ask me, I will do for each one. Elaborately we'll see. Yes. Dhanyawad ji. Dhanyawad ji. We'll be sending this file, Ji. We'll just go through This one I'll send you, yeah. Yeah. Thank you. But this is an opportunity to other revise panna. நீங்க முன்னாடி பண்ணது we will have a look. Yes, already தான் பண்ணிருக்கோம் முன்னாடி. பண்ணிருக்கோம். Yes. Thank you, Ji. Dhanyawad.